पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। शुभसायं सर्वेभ्यः। इदानीम् अस्माकं पाठः प्रचलति ज्ञानं विज्ञानसहितम् इति पाठः। तत्र सनादिधातूनां पाठविषये अस्माकम् अद्य पाठः। सनादिप्रत्ययाः इति अहं गतकक्षायाम् उक्तवान्। शब्देभ्यः विशेषार्थं बोधयितुं केचन प्रत्ययाः भवन्ति, यथा तेषां नाम भवति तद्धितप्रत्ययाः। यथा भारतीयः, भारते यः जन्म प्राप्तवान्, भारते भवः भारतीयः, विनतायाः पुत्रः वैनतेयः इत्यादीनि सस्यैव शब्दस्य विशेषम् अर्थं बोधयितुं तस्य पुत्रः, तस्य सम्बद्धिजनः, अनन्तरं तस्य ग्रामीणः इत्यादिषु भिन्नेषु अर्थेषु बहवः अर्थाः सन्ति। तत्र तेषु अर्थेषु तद्धितप्रत्ययाः भवन्ति शब्देभ्यः। धातुभ्यः सामान्यतया ति प्रत्ययाः भवन्ति। परस्मैपदिप्रत्ययाः 9, आत्मनेपदिप्रत्ययाः 9, 18 प्रत्ययाः तु भवन्ति, वयं जानीमः, वर्तमानकाले, भूतकाले, भविष्यत्काले एतेषु। तथैव कृत्प्रत्ययाः अपि भवन्ति इति वयं ज्ञातवन्तः। कृत्प्रत्ययाः इत्युक्ते कर्ता, कर्म, सम्प्रदानम्, अपादानम् इत्यादिषु अर्थेषु अपि भवन्ति। एवमेव उपपदसमासेपि केचन प्रत्ययाः भवन्ति। यथा उपपदसमासं वयं जानीमः, कुम्भं करोति इति कुम्भकारः, लोहं करोति इति लोहकारः। तत्र उपपदसमासः इति एकः समासः अस्ति। तत्र कृधातोः कारः इति रूपं भवति अण् प्रत्यये। एवमेव प्रादिसमासः इत्यत्रापि अस्ति। आचरति इति आचार्यः इत्यादयः अपि प्रत्ययाः सन्ति। ते सर्वेपि कृत् प्रत्ययाः। तव्यत्, अनियर्, क्त्वा, तुमुल्, ल्यप्, क्ता, क्तवतु, अण्, यत् कार्यं कृत्यमिति यत् प्रत्ययः, यण् प्रत्ययः, एते सर्वेपि प्रत्ययाः धातुभ्यः भवन्ति कृत् नाम्ना। अतः कृत् प्रत्ययाः तदन्तशब्दाः कृदन्ताः शब्दाः इति नाम। एवमेव क्रियायाः एव విశిష్టం అర్థం, అంటే ఇంతవరకు క్రియకు చేసేవాడు, సంబంధించినది, ఇటువంటి అర్థాలలో కృత్ ప్రత్యయాలు అయ్యాయి. ఇప్పుడు ఏమవుతుంది, ఆ పనిని చేయడానికి ఇష్టపడుతున్నాడు, ఇష్టపడటం క్రియ, ఇష్టపడుతున్న వ్యక్తి అనే 3 అర్థాల్లో సన్ అనేటువంటి ప్రత్యయం ఒకటి, అనంతరం ఆ అనేటువంటి ప్రత్యయం ఒకటి, ఊ అనేటువంటి ప్రత్యయం 3 వస్తాయి. ఫస్ట్ సన్. ఉదాహరణార్థం యహ పఠితుం ఇచ్చతి, రమేషः పాఠం పఠితుం ఇచ్చతి అనేటువంటి దాంట్లో పఠితుం ఇచ్చతి ఇది పదద్వయం మిలిత్వా పిపఠిష్యతి ఇది వయం వక్తుం శక్నుమः. యథా రమేషः రామాయణం పిపఠిష్యతి, అస్య అర్థः अस्ति రమేషः పాఠం రామాయణం పఠితుం ఇచ్చతి. అహం ఊటీం జిగమిషామి, నామ ఊటీनगरम् अहं गन्तुम् इच्छामि इति सामान्यः अर्थः. तुमुन् प्रत्ययः अपि तत्र भवति. गन्तुम् इच्छा, इच्छति इत्यर्थे जिगमिषति, पिपठिष्यति, चिकीर्षति అని సన్ ప్రత్యయము. తర్వాత దశ లకారాలు ఉంటాయి. అత్ర దశ లకారాः अपि भवन्ति. जिगमिषति, अनन्तरं लिट् लकारः, लङ् लकारः, सर्वेपि लकाराः भवन्ति. वर्तमानकाले अधुना वयं पठामः, यतः भगवद्गीतायां बहवः तादृशप्रत्ययाः सन्ति. सन् प्रत्ययानन्तरमेव इच्छा
इच्छति इत्युक्ते वर्तमानकालः, भूतकालः, भविष्यत्कालः इति लकारार्थः। इच्छा इत्यर्थे पिपठिषा इति कश्चन प्रत्ययः भवति। जिगमिषा అంటే गन्तुम् इच्छा, मम गन्तुम् इच्छा अस्ति इत्यर्थः वाक्यं वक्तव्यं, तर्हि मम जिगमिषा अस्ति। इदानीं मम चिकीर्षा नास्ति, परीक्षा अस्ति, अतः कक्ष्यां न जिगमिषामि इत्युक्ते कक्षకు తరగతికి వెళ్ళాలని అనుకోవటం లేదు। కక్షాయాः జిగమిషా నాస్తి, వెళ్ళాలనేటువంటి కోరిక లేదు। ఇది అర్థద్వయం, కోరిక కోరుకుంటున్నాడు అనయోः मध्ये भेदः अस्ति। इत्युक्ते युयुत्सा युयुत्सवः युयुत्सति इति धातुः। जिगमिषति जिगमिषा, पिपठिषति पिपठिषा, चिकीर्षति चिकीर्षा, जिज्ञासते जिज्ञासा। मम इदानीं बहवः जिज्ञासाः सन्ति परीक्षायां, भवतां सर्वेषामपि बहवः जिज्ञासाः सन्ति, ज्ञातुम् इच्छाः सन्ति इति वयं वदामः। एवमेव पिपासा, पातुम् इच्छा अस्ति, बुभुक्षा अस्ति, भोक्तुम् इच्छा अस्ति। पूजां चिकीर्षा अस्ति, पूजां कर्तुम् इच्छा अस्ति, पूजां चिकीर्षति, पूजायाः चिकीर्षा अस्ति इति भागद्वयम्। तस्मिन्नेव सन् अनन्तरं तृतीयः कश्चन प्रत्ययः भवति उ इति प्रत्ययः, यस्य अर्थः अस्ति तृच् प्रत्ययसमानः। कर्ता इति वयं वदामः खलु, कर्ता, धाता, श्रोता, यः शृणोति सः श्रोता। एवमेव यः कर्तुम् इच्छति, इच्छार्थे चिकीर्षति इति भवति, अनन्तरं कर्ता इव चिकीर्षुः। यथा दुर्योधनः राज्यं शासितुं चिकीर्षुः, शासनं कर्तुं सः इच्छुकः अस्ति, इच्छुकः इत्यर्थः। सर्वेपि सेनायां विद्यमानाः सर्वेपि सैनिकाः युयुत्सवः सन्ति, नाम योद्धुम् उत्सुकाः सन्ति इत्यर्थे युयुत्सवः इति शब्दः भवति बहुवचने। एवं तत्र सन् प्रत्ययः, आ प्रत्ययः, अनन्तरम् उ इति प्रत्ययः, त्रयः प्रत्ययाः भवन्ति। त्रिषु प्रत्ययेषु प्रथमं सन् अनिवार्यं, सन् अनन्तरं लट् लकारः, सन् अनन्तरम् आ इच्छार्थे प्रत्ययः, सन् अनन्तरम् उ प्रत्ययः कर्तृर्थे। एवं क्रमः अस्ति, तद्वयम् अद्य पठामः। एषः प्रस्तावः अस्ति एषः। इदानीम् एतेषां विग्रहवाक्यं पश्यन्तु। श्लोके विद्यमानपदानां युयुत्सवः इत्युक्ते कः अर्थः? योद्धुम् इच्छवः सैनिकाः। इच्छवः इति सैनिकानां विशेषणं। यदि तदेव युयुत्सति इत्युक्ते क्रियापदं वर्तमानकाले लट् लकारे, किन्तु यस्य अर्थः अस्ति योद्धुम् इच्छति एकवचने, योद्धुम् इच्छन्ति बहुवचने। अस्तु, द्वितीयं युयुत्सुम् इति शब्दे युयुत्सुः एव शब्दः, उपरि बहुवचने अस्ति, अत्र एकवचने अस्ति, किन्तु द्वितीया विभक्ति। अहं युयुत्सुम् अर्जुनं दुर्योधनं द्रष्टुम् इच्छामि इति धृतराष्ट्रः उक्तवान्, अथवा युयुत्सून् सैनिकान् ज्ञातुम् इच्छामि, अथवा युयुत्सूनां सैनिकानां विषये अहं ज्ञातुम् इच्छामि इति कः उक्तवान्? धृतराष्ट्रः। कम् उक्तवान्? विदुरम् उक्तवान्। एवमेव युयुत्सुः इति उकारान्तशब्दः कर्ता इत्यर्थः। तत्र सप्तविभक्तयः भवन्ति अग्रे, तदनन्तरं पठामः। इदानीम् अत्र कर्तृर्थे युयुत्सुः, युयुत्सवः, युयुत्सुम् इति रूपाणि सन्ति। अग्रे आरुरुक्षोः, आरुरुक्षुः इति प्रथमा विभक्तिः। आरोढुम् इच्छुः, यः वृक्षस्य आरोहणं कर्तुम् इच्छति, इच्छुकः अस्ति, सः आरुरुक्षुः। तस्य षष्ठीविभक्तौ आरुरुक्षोः। गुरुः गुरु गुरवः, गुरोः गुर्वोः गुरूणाम् इति रूपं भवति। अग्रे
जिज्ञासुः तपस्विनः परब्रह्म जिज्ञासवः सन्ति परब्रह्मपदार्थविषये ज्ञातुम् इच्छुकाः सन्ति इच्छवः सन्ति इति एवं सन् प्रत्ययः सन् प्रत्ययानन्तरं यः प्रत्ययः अस्ति तस्मिन् विषये अद्य वयं पठामः एतावत्पर्यन्तं यत् पठितं तत्र सन्देहः अस्ति कस्यापि प्रश्नः अस्ति महोदय एकवारं वदतु महोदय इदानीं पाठं पठामः पाठस्य अनन्तरं पुनः विस्तृतवर्णनमस्ति तत्र वयं पुनः पठिष्यामः अस्तु एकवारं कृपया హలో నేను క్లాస్లో ఉన్నాను 8ంటికి ఫోన్ చేయడం మీకు నేను क्षम्यताम् इदानीम् अत्र सम्भाषणं पठामः सम्भाषणानन्तरं प्रत्येकम् उः प्रत्ययः कथं भवति तत्सर्वं वयं पठामः छात्र आचार्ययोः मध्ये सम्भाषणमस्ति तत्र छात्रः वदति गुरो अहं विज्ञानं पिपठिष्यामि कृपया मां बोधयतु सः किं वदति अहं विज्ञानं पठितुम् इच्छामि इति वक्तुम् इच्छति विवक्षते सः वक्तुम् इच्छति विवक्षते किम् अहं विज्ञानं पठितुम् इच्छामि इत्यर्थे पठधातोः पिपठिष्यामि एकमेव पदं वयं प्रयोक्तुं शक्नुमः अत्र प्रक्रियायां सामान्यं किञ्चित् विशदीकरोमि बहुत्र परिवर्तनानि भवन्ति यथा लिट् लकारे बभूव चखाद लिलेख इति धातुरूपद्वयं प्राप्नोति అంటే లిట్ లకారం రూపాలు చూస్తుంటే మీరు రెండు ధాతువే డబల్ అవుతుంది ఉవాచ బభూవ భూనే రెండు సార్లు వచ్చి తర్వాత ఆల్పా ప్రాణం గై బభూవ పపాఠ పఠ ధాతుకి లిట్లకారం పపాఠ అలా ఫస్ట్ ధాతు ద్విత్వం అవుతుంది తర్వాత షా శతి శతి అనేటువంటి హ్రస్వం వస్తుంది శతి శతః శంతి శసి శతః శథ శామి శావః శామః एवं वर्तमानकाले भवति एवमेव भूतकाले भविष्यत्काले दशलकारेषु रूपाणि भवन्ति इति सामान्य प्रक्रिया కొన్ని చోట్ల ఈకారం వస్తుంది కొన్ని చోట్ల రాదు ఇవన్నీ మనం అభ్యాసం ద్వారా తెలుసుకోవాలి లేదు శాస్త్రం చదివి తెలుసుకోవాలి దానికన్నా మనం గట్టిగా ఒక 50-60 ధాతువులు నిత్య ప్రయోగం చేస్తాము అక్కడ ఏ ధాతువు ఉంది ధాతువు రూపం ఏంటనేది గుర్తు తెచ్చుకోవడం తేలిక లేదు భగవద్గీత చదువుతున్నప్పుడు అంటే అనుప్రయుక్త వ్యాకరణం అని అంటాం అప్లైడ్ గ్రామర్ అని వ్యాకరణ సూత్రాలు అన్నీ చదివి దాని అర్థం తెలుసుకొని 2000 ధాతువుల రూప ప్రక్రియ సాధించడం ఒక పద్ధతి లేదు మనం ఏ గ్రంథాన్ని అయితే చదువుతున్నామో ఆ గ్రంథంలో ఉన్న శబ్దం పర్టికులర్ శబ్దాన్ని డిక్షనరీ ద్వారానో ధాతు రూపాల ద్వారానో తెలుసుకొని ఇక్కడ ఈ ధాతువు ఉంది ఇది అర్థము అని తెలుసుకోవడం తేలిక అల్ప ప్రయాసము లేని పక్షంలో మీరు 2000 ధాతువుల యొక్క రూపాలు చదువుకొని చేయడం కష్టమవుతుంది अतः इदानीं मम कथनस्य तात्पर्यमस्ति अत्र 25 धातूनां रूपाणि वयं पश्यामः अतिरिक्ततया भगवद्गीतायां वा रामायणं वा ये धातवः सन्ति तेषां विषये पृथक् पठनं सरलं तत्तद्धातोः अध्ययनं सरलम् इदानीम् एकमस्ति पिपठिष्यति वर्तमानकाले तस्यैव उत्तमपुरुषे पिपठिष्यामि अहं पिपठिष्यामि आवां पिपठिष्यावः वयं पिपठिष्यामः इति रूपं भवति प्रथमवाक्यस्य अर्थम् अवगतवन्तः खलु आं महोदय इदानीं द्वितीयं वाक्यं तस्य उत्तरं पश्यन्तु वत्सा किमर्थं भवान् शास्त्रं विहाय आधुनिकं विषयं पिपठिष्यति छात्रः वदति गुरो यद्यपि विज्ञानम् आधुनिकविषयः इति प्रसिद्धः तथापि अस्माकं ऋषयः अपि वैज्ञानिकाः एव आसन् खलु अतः जिज्ञासे अहं जिज्ञासे इति अत्र जिज्ञासते जिज्ञासेते जिज्ञासन्ते इति ज्ञाधातुः आत्मनेपदिरूपं प्राप्नोति अतः जिज्ञासते इति प्रथमपुरुषे अहं
जिज्ञासे इति रूपं वर्धे वर्धावहे वर्धामहे चतुर्भ्यां कदा वर्धते वर्धेते वर्धन्ते वर्धसे वर्धेते वर्धत्वे वर्धे वर्धावहे वर्धामहे एवं जिज्ञासते जिज्ञासेते जिज्ञासन्ते जिज्ञाससे जिज्ञासेथे जिज्ञासध्वे अहं जिज्ञासे आवां जिज्ञासावहे वयं जिज्ञासामहे एवं रूपाणि भवन्ति। सा किम् इच्छति? विज्ञानं पिपठिष्यति। तत्र कारणं न केवलम् आधुनिकविज्ञानपठनम् अपि च भारतीयाः ऋषयः ये वैज्ञानिकाः आसन् तेषां वैज्ञानिकग्रन्थानां पिपठिषा अस्ति तस्य। तान् ग्रन्थान् पिपठिष्यति सः छात्रः इति वाक्यम्। आचार्यः पुनः वदति यदि भवान् शुश्रूषते तर्हि अहं तुभ्यं प्राचीनानां ऋषीणां योगदानं किमिति विवदिष्यामि। इदानीं तु शुश्रूषते इत्यस्य कः अर्थः किं भवितुमर्हति? श्रोतुम् इच्छामि। श्रोतुम् इच्छति। यदि शुश्रूषति शुश्रूतः शुश्रूषतः अथवा शुश्रूषते शुश्रूषेते इति लट्लकाररूपमस्ति तथा रूपं वक्तव्यं। यदि चिकीर्षुः इति अस्ति तर्हि कर्तुम् इच्छुः इति वक्तव्यम्। आ अस्ति चेत् कर्तुम् इच्छा इति वक्तव्यं। पुनः चिन्तयतु पिपठिष्यति इत्युक्ते पठितुम् इच्छति, पिपठिषा इत्युक्ते पठितुम् इच्छा, पिपठिषुः इत्युक्ते पठितुम् इच्छुः इति अर्थः वक्तव्यः। सम्यक्। इदानीं शुश्रूषते इति वर्तमानलट्लकारे अस्ति, अतः अत्र शुश्रूषते इति आत्मनेपदिरूपमस्ति, अतः इच्छति इत्यत्रापि आत्मनेपदिरूपं न करणीयम्। इच्छति सर्वदा परस्मैपदिरूपमेव अस्ति। अतः यदि भवान् श्रोतुमिच्छति इत्यर्थे शुश्रूषते तर्हि अहं तुभ्यं प्राचीनानां ऋषीणां योगदानं किमिति विवदिष्यामि। अस्य अर्थः कः? वक्तुमिच्छामि न, वदितुं नास्ति। वदति वदतः वदन्ति इत्यस्य तुमुन् रूपं वदितुं। वक्तुम् इत्युक्ते वच धातुः, तर्हि विवक्ष्यामि इति रूपं भवति। రెండింటిలో చకారము దకారము రెండు వేర్వేరు ధాతువులు, అర్థము ఒకటే. వివదిషామి అన్నా వివక్షామి అన్నా కూడా రెండిటికి అర్థం ఒకటే, కానీ రెండు వేర్వేరు ధాతువులు. అతః వివదిషామి ఇత్యस्य అర్థः कः? వక్తుమిచ్చామి ఇత్యుక్తే अस्तु गुरुवर्य कृपया विवृणोतु, कृपया भवान् श्रावयतु, अहं शुश्रूषे, अहं श्रोतुम् इच्छामि इति उक्तवान्। विज्ञानं नाम यत्किञ्चित् वस्तुनि सूक्ष्मं ज्ञानं। विज्ञानम् इत्युक्ते किम् इत्युक्ते अत्यन्तं सूक्ष्मं ज्ञानं प्रत्येकं वस्तुनि। बुद्धिशक्तेः विवेकस्य सदसदोः गुणदोषाणां च निर्धारणे सामर्थ्यं विज्ञानम् इति वक्तुं शक्यते। बुद्धिशक्तेः इत्युक्ते तत्र स्मरणं, तर्कचिन्तनम्, अवलोकनं, परीक्षणं, निरीक्षणम् इत्यादयः गुणाः भवन्ति बुद्धिशक्तेः। विवेकः इत्युक्ते तार्किकचिन्तनम्, एतद् योग्यं वा अयोग्यं वा, एतत् साधु वा असाधु वा इति वयं तार्किकविवेचनं कुर्मः, तद् विवेकः। यथा वयं वदामः कश्चन महर्षिः अथवा कश्चन बालः आकाशे डयते इति वयं वदामः, स्वाभाविकं नास्ति तद्। अस्तु, ग्रन्थेषु पुराणेषु वर्णितमस्ति, तद् पौराणिकम् अस्ति, तदानीन्तनजनानां सामर्थ्यं भिन्नम्। इदानीं कश्चन मार्गे गच्छन् कश्चन आकाशे डयते इति वयं वदामः चेत् तद् योग्यं नास्ति खलु। तद् विवेकः कार्यं करोति, एतद् योग्यमस्ति एतद् अयोग्यमस्ति, तार्किकबुद्धिः तत्र कार्यं करोति। सद् असदो, सद् इत्युक्ते वास्तवम्, असत् इत्युक्ते असत्यं। सत् असत्, किं वास्तवमस्ति किम् अवास्तवमस्ति, गुणदोषाणां,
कः गुणः कः दोषः, एतादृशकथनेन कः दोषः भवति, एतत् किमर्थं वक्तव्यं, कुत्र गुणः अस्ति, एतत् कार्यकरणे कुत्र गुणः अस्ति, कुत्र दोषः अस्ति, ये इत्यादिकं निर्धारणे सामर्थ्यं विज्ञानम् इति वक्तुं शक्नुमः। यथा इदानीं वयं सर्वेपि उपविश्य टेक्नालजि कारणेन विज्ञानकारणेन स्वगृहे उपविश्य वयं पठितुं शक्नुमः। अहं यत्किमपि वदन्नस्मि भवन्तः श्रोतुं शक्नुवन्ति। यदि 25 वर्षेभ्यः पूर्वम् एतदेव कथनं कश्चन मौखिकरूपेण वदति चेत् सामान्यः जनः अङ्गीकर्तुं न शक्नोति स्म। 10 वर्षपूर्वमपि अङ्गीकर्तुं न शक्यते स्म। अस्मासु बहवः 7-8 वर्षेभ्यः करोनातः पूर्वम् एवं समानसमये 50 जनाः अभिमुखम् उपविश्य पठितुं शक्नुवन्ति स्वगृहात् इत्यपि वयं वक्तुं न शक्नुमः। किन्तु तद् केवलं कपोलकल्पितचिन्तनं, वास्तविकरूपेण इदानीं वयं दृष्टवन्तः। तत्र तर्कसङ्गतिः अस्ति, अस्माकं बुद्धिशक्तिः अस्ति, एतत् उचितम् एतद् अनुचितम्, एतद् योग्यम् एतद् अयोग्यम् इति निर्धारणं कर्तुं शक्नुमः। तत्र कारणम् अस्माकं सर्वेषामपि गूगुल् मीट् सञ्चालनस्य विज्ञानमस्ति। अस्मिन् विषये अस्माकं किञ्चिदिव ज्ञानं प्राप्तमस्ति, टेक्नालजि वा सैन्स् विषये एतावद् वयं प्राप्तवन्तः। अतः वयं वक्तुं शक्नुमः। अन्यान् विषयान् वयं वक्तुं न शक्नुमः, किन्तु वक्तुं यत् सामर्थ्यमस्ति तत् विज्ञानं। मम हृदयं कथं कार्यं करोति, यदि हृदयं न भवति चेत् मनुष्यः कथं जायते, तत् सर्वं विज्ञानविषये भवन्तः अवगन्तुं शक्नुवन्ति। अग्रे बहवः ऋषयः तादृशान् बहून् विषयान् उक्तवन्तः। वैशेषिकदर्शने भूकेन्द्रितसिद्धान्तः इत्यादि किं गुरुत्वाकर्षणशक्ति इत्यादयः सिद्धान्ताः सन्ति। आयुर्वेदः अस्ति, अस्माकं शरीरनिर्माणमस्ति। एतादृश बहून् विषयान् ऋषयः अस्मान् उक्तवन्तः। अतः ते सर्वेपि वैज्ञानिकाः एव आसन्। तर्हि झटिति तस्य सन्देहः आगतः, ते के? आर्यभट्टः, भास्करः, गौतमः, कणादः, भारद्वाजः, चरकः, सुश्रुतः इत्यादयः बहवः। एतैः खगोल गणित आयुर्वेद शिल्पशास्त्रादिषु ग्रन्थाः रचिताः। आर्यभट्टः, भास्करः खगोलशास्त्रस्य ज्योतिषम् आस्ट्रानमि विषये लिखितवन्तः। गौतमः किं लिखितवान्? न्यायसूत्राणि लिखितवान्। कणादोपि वैशेषिकं न्यायं च लिखितवान् अस्ति। भरद्वाजः गणितकार्यं लिखितवान् अस्ति। चरकः, सुश्रुतः आयुर्वेदग्रन्थाः एवं अन्य शिल्पशास्त्रादिग्रन्थेषु बहून् ग्रन्थान् रचितवन्तः एते। आर्यभट्टस्य विषयं मां किञ्चित् विवृणोतु। अहम् आर्यभट्टस्य विषये जिज्ञासे इति सः सामान्यवाक्येन उक्तवान् अस्ति। आर्यभट्टविषये ज्ञातुम् अहम् इच्छामि इति वाक्यं कथं वक्तुं शक्नुमः? आर्यभट्टस्य विषये अहं जिज्ञासे इति प्रयोगः भवितुमर्हति। अग्रे आचार्यः कुतो न? अरे भवान् पृच्छति अहं किमर्थं न वदामि, किमर्थं न? शृणोतु। आर्यभट्टः खगोलशास्त्रज्ञः। खम् इत्युक्ते आकाशः। आकाशे विद्यमानानां विभिन्नगोळानां ग्रहनक्षत्रादीनां सर्वेषामपि गमनं, तत्र गणितीयप्रक्रिया इत्यादि सर्वमपि वदति खगोलविज्ञानं। तस्य शास्त्रस्य ज्ञाता शास्त्रज्ञः। खगोलशास्त्रं जानाति इति खगोलशास्त्रज्ञः। अहं पूर्वम् उक्तवान्, सर्वं जानाति इति सर्वज्ञः, वेदं जानाति इति वेदज्ञः। अत्र कः समासः अस्ति? कोऽपि वक्तुं शक्नोति? ఉపపదసమాసः। ఉపపదసమాసः. దానికి ఉదాహరణ చెప్తున్నాను. రెండవ పదము క్రియాపదము జానాతి, కరోతి. మొదటి పదము కర్మపదము కానీ సామాన్య శబ్దము ఉంటుంది. కుంభం కరోతి కుంభకారः, సర్వం జానాతి సర్వజ్ఞः, వేదం జానాతి వేదజ్ఞः, వేదం వేత్తి ఇది వేదవిత్. అక్కడ కృత్ ప్రత్యయము ఉన్నది. ఉపపద సమాసం అంటే క్రియాపదానికి
పూర్వము ఉన్న ఒక ఉపపదము ద్వారా సమాసం జరుగుతుంది. దాన్ని ఉపపద సమాసం అంటాం. సామాన్యంగా విగ్రహ వాక్యంలో ఎక్కడ కూడా క్రియాపదం ఉండదు. ఉపపద సమాసముని ప్రాది సమాసాన్ని విడిచిపెట్టి. విగ్రహ వాక్యంలో క్రియాపదం ఉన్నదంటే రెండే చోట్ల. ఒకటి ప్రాది సమాసము, రెండవది ఉపపద సమాసము. రెండింటిలో తేడా ఏం లేదు. రెండవ పదము క్రియాపదము, మొదటిది ఉపసర్గ అయితే ప్రాది సమాసం, ప్రాపరాప ప్రాది సమాసము. మామూలు శబ్దం అయితే ఉపపద సమాసము. ఈ రెండింటికి ఇదే భేదం. యథా ఆచార్య, ప్రాచార్య, ఉపాచార్య ఏతాని సర్వాణి పదాని ప్రాది సమాసస్య ఉదాహరణాని. వేదవిత్ వేదజ్ఞ, శాస్త్రజ్ఞ, సర్వజ్ఞ, కుంభకార, లోహకార ఏతాని సర్వాణి ఉపపద సమాసస్య ఉదాహరణాని సంతి. అవగతవంతః? आं महोदय. सम्यक्. एतदपि तत्पुरुषसमासस्यैव भेदः. उपपदं उत्तरपदमेव करोति इति कारः, जानाति इति ज्ञः, वेत्ति इति वित्. उत्तरपदस्यैव अर्थप्रधानः. अतः तत्पुरुषसमासस्यैव भेदाः सन्ति. एषः विषये परीक्षायां नागच्छति, चिन्तां न कुर्वन्तु. इदानीम् अग्रिमं वाक्यं पश्यामः. तदीये आर्यभट्टीये, आर्यभट्टस्य इदम् आर्यभटीयम्, आर्यभट्टस्य सम्बद्धम् इत्यर्थे आर्यभटीयम् इति ग्रन्थस्य नाम भवति. यथा भारतीयः, भारते भवः भारतीयः, विनतायाः पुत्रः वैनतेयः. वाल्मीकीये, रामायणे यदा भवन्तः पश्यन्ति वाल्मीकीये आदिकाव्ये इति भवति. अत्र वाल्मीकीये इति शब्दस्य कः अर्थः? वाल्मीकिचेत, वाल्मीकेः सम्बद्धम् इदं काव्यम् अथवा अयं ग्रन्थः इत्यर्थः. पुनः शृण्वन्तु. वाल्मीकीयम् इत्युक्ते वाल्मीकेः इदं पुस्तकम् अथवा इदं काव्यं वाल्मीकीयं नपुंसकलिङ्गे, अथवा वाल्मीकीयः इत्यपि वक्तुं शक्नुमः. ग्रन्थः इत्यर्थः. एवमेव आर्यभटीयम् इत्युक्ते आर्यभट्टस्य अयं ग्रन्थः आर्यभटीयः, तस्मिन् आर्यभटीये. अत्र तद्धितप्रत्ययः अस्ति. आवश्यकं चेत् लिखन्तु. एतत् सर्वं भवन्तः पुस्तकेषु वा टिप्पण्यां वा लिखन्तु. अत्र तद्धितप्रत्ययः अस्ति. अहं पूर्वमपि उक्तवान् खलु, आर्यभट्टशब्दः तस्मात् प्रत्ययः, अतः तद्धितप्रत्ययः. अस्तु. सः किं कृतवान्? तदीये इत्युक्ते तस्य इदं तदीयम्, అతనికి సంబంధించినది. ఇక్కడ కూడా సమాన ప్రత్యయం ఈయ. తస్య ఇదం తదీయం, ఆర్యభట్టస్య ఇదం ఆర్యభటీయం, వాల్మీకేః ఇదం వాల్మీకీయం. అన్ని చోట్ల కూడా ఈయ అనేటువంటి ప్రత్యయం. అస్తు. అగ్రే చలామः. సः किं कृतवान्? वृत्तस्य गणनं. वृत्तं भवति, वृत्तस्य व्यासः कथं गणनीयः, व्यासार्थः कथं गणनीयः, डिग्रीस् कोणं कथं गणनीयम् इत्यादिकं सर्वं सः पाठितवान्. त्रिकोणमितिः, ट्रिग्नोमेट्री इति वयं वदामः आङ्ग्लभाषां, तत्. कारणं किं? ग्रहाः सर्वेपि वृत्ताकारे भवन्ति. अतः तेषां गणना कथं? तेषां गमनं वृत्ताकारे भवति, चलनम्. अतः तस्य कथं गणनम्? एवमेव ग्रहसञ्चारः कथं? तेषाम् एङ्गिल्स् अपि भवन्ति. अमुकदिशात् अमुकदिशं गन्तुम् एतावत् इति ट्रिगोनोमेट्री अपि भवति. ग्रहाणां सञ्चारः, वेगः, दूरं, तस्य मापनं कथं, तस्य आकारः कथं, वेगः कथम् इति ग्रहसञ्चारविषयः. ग्रहाणां सञ्चारः, भावार्थे अण् प्रत्ययः, सञ्चरति इति सञ्चारः, भावार्थः. परिधिः, परिधिः इति वयं किं वदामः? चुट्टुकोलता वक्तुं शक्नुमः. आम्. तेषां परिधिः. क्षेत्रव्यवहारः, व्यासं, दीर्घचतुरस्रं चेत् तस्य व्यासः कथं गणनीयः इत्यादिकं सर्वं सः उक्तवान्. एवमेव कालस्य विविधघट्टाः, कालस्य కన్నురెప్పపాటు దగ్గర నుంచి మొదలుకొని
శని గమనానికి ఎంత కాలం పడుతుంది, ఎన్ని సంవత్సరాలు పడుతుంది, కాంతి వేగము ఎన్ని సంవత్సరాలు, అలా ఒక సమయాన్ని సంబంధించిన కొలతలన్నీ చెప్పడం జరిగింది. వివిధ ఘట్టాः సెకండ్, మినిట్, హోరా, दिनं, सप्ताहः, मासः, वर्षम् इति वयं सामान्यतया गणयामः. किन्तु सेकण्ड् मध्येपि इतोपि कति भागाः भवन्ति, एकनिमेषाभ्यन्तरे होराभ्यन्तरे कति निमेषाः भवन्ति, अर्धहोराभ्यन्तरे कथं गणना, मुहूर्तनिर्णयं कथम् इति विषये सः सर्वान् विषयान् उक्तवान् अस्ति. विविधघट्टान् उक्तवान्. भूमण्डलस्य स्वरूपं भूमेः स्वरूपं कथम् इत्यादयः बहवः विषयाः वर्णिताः सन्ति. कुत्र? आर्यभट्टीये ग्रन्थे. अग्रे वैद्यकीये अपि बहवः परिश्रमम् अकुर्वन् इति श्रूयते. अहं लोके शृणोमि, लोके एवं श्रूयते, भारतीयाः ऋषयः वैद्यशास्त्रे अपि, वैद्यकं नाम वैद्यशास्त्रं, वैद्यकसम्बद्धं वैद्यस्य सम्बद्धं वैद्यकं, वैद्यकसम्बद्धं शास्त्रं वैद्यकीयं शास्त्रं, मेडिकल् सैन्स् इति वयं वक्तुं शक्नुमः. वैद्यकीये शास्त्रे अपि बहवः परिश्रमं कृतवन्तः इति अहं श्रुतवान्. किं तत् सत्यं वा इति तदा वदति सत्यं. चरकसुश्रुतवाग्भटादयः बहवः तत्काले एव शस्त्रचिकित्साविधानं प्रतिपादितवन्तः. शस्त्रचिकित्सा कथं करणीया, तत्र कालः कः उचितः अस्ति, तस्मै कथं एनस्थीशिया सदृशं दातव्यमस्ति इत्यादिकं सर्वमपि तत्र वर्णितमस्ति. सुश्रुतसंहितायाः छेद्यः, भेद्यः, लेख्यः, वेद्यः, एष्यः, आहार्यः, विस्राव्यः, सीव्यश्च इति अष्टविधाः शस्त्रचिकित्साक्रमाः निरूपिताः. छेद्यः इत्युक्ते छेत्तुं योग्यं, कोयडं. भेद्यः इत्युक्ते విరక్కొట్టడం. ఎముకలు అటువంటి వాటిల్లో ఒక్కోసారి అవసరమైనప్పుడు ఎముకలు భేద కూడా చేయాల్సి వస్తుంది. లేఖ్యः, లేఖ్యः इत्युक्ते लेखितुं योग्यमिति भावार्थः, सैन्स् शब्दः. वेद्यः, एष्यः, आहार्यः, विस्राव्यः, सीव्यः. सीव्यः అంటే स्टिचिङ्ग्. तावत्पर्यन्तम् अहं ज्ञातुं शक्तवान्. परन्तु कोशेषु पश्यन्तु, नो चेत् अग्रिमकक्षायां वयं चिन्तयामः. एतादृश शस्त्रचिकित्साक्रमाः, ప్రకారాలు కాదు. ముందర ఛేద్యము కొయ్యాలి, తర్వాత అవసరం లేని దాన్ని కట్ చేసి భేద్యం చేసి తీసేయడము, అక్కడ అవసరమైనటువంటి ఔషధాదులు రాయడము, ఇలా క్రమము 8 రకాల సోపానాలు. చివరిది ఏమిటంటే కుట్లు వేయడంతో పూర్తవుతుంది. ఏవం అష్టవిధాः శస్త్రచికిత్సాక్రమాः నిరూపితాः. ప్రకారాలు కాదు, ఇది క్రమలు. అంటే మొదటిది, రెండవది, మూడవది, ఇట్లా 8 రకాల మార్గాలు, మొదటి దాని స్టెప్స్ అనొచ్చు, సోపానాలు చెప్పడం జరిగింది. సుశ్రుత సునమ్య చికిత్స, ప్లాస్టిక్ సర్జరీ इति शब्दस्य सुनम्य चिकित्सा इति भावार्थः. कर्मणि निपुणः आसीत् इति बहवः वैदेशिकाः अपि अङ्गीकृतवन्तः. प्रमाणानि अपि सन्ति. वेदपुराणेष्वपि वैद्यकीय आयुर्वेद प्राणिविज्ञानमनोविज्ञानादयः विषयाः वर्तन्ते. वेदेषु पुराणेष्वपि वैद्यकीय आयुर्वेद प्राणिविज्ञान मनोविज्ञान, ह्यूमन् सैन्स् इति वयं वदामः, एवं मनोविज्ञानं सैकालजि इत्यादयः विषयाः बहवः सन्ति इति सः उक्तवान्. अग्रे शिष्यः वदति, आचार्य, विज्ञानं पिपठिषुः जिज्ञासुश्च अस्मि अहम्. अहं कीदृशः अस्मि इत्युक्ते पिपठिषुः. तस्य अर्थः कथं वक्तव्यः, कोऽपि वक्तुं शक्नोति? ज्ञातुम् इच्छुः पिपठिषुः. जिज्ञासुः ज्ञातुम् इच्छुः. कृपया मां बोधयतु. अहम् एतत् पठितुम् इच्छामि, अहं पठितुम् इच्छुः अस्मि इति उक्तवान्. तदा ज्ञानविज्ञानयोः अध्ययनं सर्वेणापि अवश्यं कर्तव्यं. यदि भवान् इच्छति तर्हि उपदिदिक्षामि. एतस्य अर्थः कः?
उपदेष्टुम् इच्छामि। उपदेष्टुम् इच्छामि दिश धातुः उपदेष्टुम् अहम् इच्छामि त्यजतु चिन्तां चिन्तां भवान् त्यजतु अहं भवन्तं पाठयिष्यामि अहं भवन्तं पाठयितुम् इच्छामि पिपाठयिष्यामि उपदिदिक्षामि अतः भवान् पठतु इति उक्तवान्। अत्र सम्भाषणे मुद्रितानां पदानां विग्रहवाक्यम् अधः लिखितमस्ति पुरतः स्थिते रिक्तस्थाने तानि पदानि यथा उदाहरणं लिखन्तु। पठितुम् इच्छामि पठिष्यामि पठितुम् इच्छति पिपठिष्यति ज्ञातुम् इच्छामि जिज्ञासते जिज्ञासे आत्मनेपदी उत्तमपुरुषः वन्दे वन्दे जिज्ञा यदि इच्छति चेत् जिज्ञासते किन्तु इच्छामि जिज्ञासे श्रोतुम् इच्छामि शुश्रुते शुश्रूषते इच्छति खलु शुश्रूषते यदि इच्छामि चेत् किं भवति शुश्रूषे शुश्रूषे वदितुम् इच्छामि विवदिष्यामि सम्यक् पठितुम् इच्छुः पिपठिषुः ज्ञातुम् इच्छुः जिज्ञासुः उपदेष्टुम् इच्छामि उपदिदिक्षामि। इदानीं नियमान् पठामः क्रमशः। एतस्मिन् सम्भाषणे पूर्वतनेषु गीतावाक्येषु आदौ पाठस्य यानि वाक्यानि सन्ति तत्र स्थूलाक्षरेषु मुद्रितानि सन् प्रत्ययान्तानि पदानि सन्ति। अधुना वयं सन्नन्तानां ज्ञानं प्राप्नुवाम। धातोः इच्छा इत्यर्थे सन् प्रत्ययः भवति यथा पठु सन् ततः पठ इत्यस्य द्वित्वं पठु पठु सन् ततः शिष्टायां प्रक्रियायां कृतायां ठकारस्य गमनम् अकारस्य इकारः अनन्तरं सकारस्य सन् मध्ये नकारस्य गमनं सकारात् पूर्वम् इकारः इकारस्य आगमनानन्तरं षकारः अनन्तरं ति प्रत्ययः क्रमेण पिपठिष्यति इति रूपं भवति। नियमाः बहवः सन्ति तस्य सर्वस्यापि प्रत्येकं पदस्य पठने कष्टं भवति। यथा पिपठिष्यति ह्रस्वः पिपठिष्यामि दीर्घः कथं भवति तस्य अपेक्षया रूपस्मरणं सरलम् इति चिन्तयामः। अग्रे वदति किं पठधातोः सन् प्रत्यये लट् लकारे एतानि रूपाणि भवन्ति कानि पिपठिष्यति पिपठिष्यतः पिपठिष्यन्ति पिपठिष्यसि पिपठिष्यथः पिपठिष्यथ पिपठिष्यामि पिपठिष्यावः पिपठिष्यामः। पठितुम् इच्छा इत्यर्थे इच्छा इत्यर्थे पिपठिषा यथा पठितुम् इच्छति पिपठिष्यति पठितुम् इच्छा पिपठिषा पठितुम् इच्छुः कर्ता पिपठिषुः इति रूपं भवति। किन्तु पिपठिषा इति आकारान्तशब्दः रमाशब्दवत् भवति। सः पिपठिषां व्यक्तीकरोति पठितुम् इच्छां व्यक्तीकरोति बयटिకి చెప్తున్నాడు अहं पिपठिषया ग्रन्थालयं गच्छामि तया इच्छया तृतीया भावार्थे यथा दुःखेन बाधया श्रद्धया भवति तथा पिपठिषया अहं ग्रन्थालयं गच्छामि। एवं सप्तविभक्तिषु रूपाणि भवन्ति पिपठिषा इत्यस्य पिपठिषुः इत्यस्यापि सप्तविभक्तिषु रूपाणि भवन्ति। पुंलिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च भवति। पुंलिङ्गे अपि स्त्रीलिङ्गेपि नपुंसकलिङ्गेपि उकारान्तः शब्दः गुरुशब्दवत् पुंलिङ्गे धेनुशब्दवत् स्त्रीलिङ्गे नपुंसकलिङ्गे मधुशब्दवत् रूपाणि भवन्ति। किन्तु केवलं शुद्धसन् प्रत्यये पिपठिष्यति पिपठिष्यतः पिपठिष्यन्ति इत्यत्र दशलकाराः अपि भवन्ति। इदानीं सद्यः वयं वर्तमानकाले एव चिन्तनं करिष्यामः। इदानीम् एतानि पदानि परिशीलयतः। पठितुम् अर्थः दत्तः अस्ति इच्छति पिपठिष्यति पठितुम् इच्छा पिपठिषा पठितुम् इच्छुः पिपठिषुः। एतस्य वाक्यप्रयोगः कथं भवति इति एकवारं वदामि। रामः बालः रामायणं पिपठिष्यति बालः रामायणं पिपठिष्यति।
बालस्य रामायणे पिपठिषा अस्ति। अत्र सप्तमी अपि भवितुमर्हति। రామాయణస్య పిపఠిషా అస్తి। రామాయణము మీద చదవాలనే శ్రద్ధ ఉంది, ఇచ్చ ఉంది, రామాయణము యొక్క చదవాలనేటువంటి కోరిక ఉన్నది। షష్ఠి अपि शक्यते, सप्तमी अपि शक्यते, आधारत्वमपि अस्ति, सम्बन्धार्थमपि अस्ति। अतः कथं बालः रामायणस्य बालस्य रामायणे पिपठिषा अस्ति। अस्ति అనేది ముఖ్య క్రియాపదం అయిపోయింది। ఇక్కడ కర్త పిపఠిష కాబట్టి రామః బాలః అని ప్రథమా విభక్తిలో ఉండదు। బాలస్య ఇచ్ఛా అస్తి, కాస్తి పిపఠిషా అస్తి। కస్మిన్ రామాయణే పిపఠిషా అస్తి ఇది వాక్యం। బాలः రామాయణస్య పిపఠిషుః కర్తకు విశేషణం కాబట్టి బాలः ప్రథమా విభక్తి, పిపఠిషుః अपि प्रथमा विभक्ति। बालाः पिपठिषवः सन्ति इति बहुवचनेपि प्रयोगः भवति इति वयं ज्ञातवन्तः। अस्तु, इदानीम् एकैकं रूपं पठामः। कर्तुम् इच्छति चिकीर्षति, कर्तुम् इच्छा चिकीर्षा, कर्तुम् इच्छुः चिकीर्षुः। मोक्तुं नाम मोक्षं प्राप्तुम् इत्यर्थः। मोक्तुम् इच्छति मुमुक्षति, मोक्तुम् इच्छा भवति मुमुक्षा, मोक्तुम् इच्छुः मुमुक्षुः। मुमुक्षवः बहवः साधवः हिमालये भवन्ति इत्युक्ते मोक्षं प्राप्तुम् इच्छवाः इच्छुकाः इत्यपि अर्थः। खादितुम् इच्छति चिखादिशति, खादितुम् इच्छा चिखादिशा, खादितुम् इच्छुः चिखादिषु। एकवारं भवन्तः अपि म्यूट् मध्ये पठन्तु, सम्यक् भवति। वदितुम् इच्छति विवदिशति, वदितुम् इच्छा विवदिशा, वदितुम् इच्छुः विवदिषुः। वक्तुम् इच्छति विवक्षति, वक्तुम् इच्छा विवक्षा, वक्तुम् इच्छुः विवक्षुः। पातुम् इच्छति पिपासति, पातुम् इच्छा पिपासा, पातुम् इच्छुः पिपासुः। अत्र वयं संहितैकपदे नित्या इति वाक्यं पठित श्लोकं स्मरामः। सन्धिः कुत्र भवति कुत्र न भवति इति अहम् उक्तवान्। संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु विवक्षा, वक्तुम् इच्छा। यः इच्छति तस्य इच्छा भवति चेत् वाक्ये सन्धिं कर्तुं शक्नोति। यः वदति तस्य वक्तुम् इच्छा नास्ति चेत् सन्धेः न वदति चेदपि सन्धिं चिन्ता नास्ति। किन्तु एकपदे समासे धातूपसर्गयोः सन्धिः अनिवार्या। वाक्ये विवक्षाम् अपेक्षते, वक्तुः इच्छाम् इच्छति इत्यर्थः। पातुम् इच्छति पिपासति, पिपासा पिपासुः। दातुम् इच्छति दित्सति, जागरूकतया पश्यन्तु। यथा पिपासति इतिवत् न भवति, दातुमिच्छति दित्सति, दित्सा दित्सुः। जेतुमिच्छति जिगीषति, जिगीषा जिगीषुः। योद्धुम् इच्छति युयुत्सति, युयुत्सा युयुत्सुः। लब्धुमिच्छति लिप्सति, लिप्सा लिप्सुः। प्राप्तुम् इत्यर्थः, लब्धुम् इच्छति। ज्ञातुमिच्छति जिज्ञासते, जिज्ञासा जिज्ञासुः। श्रोतुमिच्छति शुश्रूषते, शुश्रूषा शुश्रूषुः। अत्र ज्ञातुमिच्छते इत्यादीनि आत्मनेपदिरूपाणि प्राप्नुवन्ति, अन्यानि परस्मैपदिरूपाणि भवन्ति। तर्हि कुत्र आत्मनेपदी कुत्र परस्मैपदी अग्रे अधः अस्ति, पठामः। द्रष्टुमिच्छति दिदृक्षते, दिदृक्षा दिदृक्षुः। वन्दितुमिच्छति विवन्दिषते, विवन्दिषा विवन्दिषुः। वर्धितुमिच्छति विवर्धिषते, विवर्धिषा विवर्धिषुः। अत्र उपसंहारं जिज्ञासते, शुश्रूषते, दिदृक्षते, विवन्दिषते, विवर्धिषते इत्येषां तु पदान्तानाम् इमानि रूपाणि भवन्ति। नाम सन्प्रत्ययानन्तरं केचन धातवः परस्मैपदिरूपं प्राप्नुवन्ति, केचन धातवः आत्मनेपदिरूपं प्राप्नुवन्ति,
कुत्र परस्मै कुत्र आत्मनेपदी इति लिस्ट् कण्ठस्थीकरणस्य अपेक्षया यदा यदा वयं पठामः तदा स्मरणं सरलम्। इदानीं जिज्ञासा शुश्रूषा दिदृक्षा विवन्दिषा विवर्धिषा एतानि आत्मनेपदी धातुरूपाणि प्राप्नुवन्ति। अन्यानि परस्मैपदी इति वयं ज्ञातवन्तः। तथैव तस्य रूपाणि वर्धते वर्धेते वर्धन्ते वर्धसे वर्धेथे वर्धत्वे वर्धे वर्धावहे वर्धामहे इव जिज्ञासते जिज्ञासेते जिज्ञासन्ते जिज्ञाससे जिज्ञासेथे जिज्ञासध्वे जिज्ञासे जिज्ञासावहे जिज्ञासामहे इति रूपाणि भवन्ति। आत्मनेपदीरूपाणि वयं जानीमः एव। एकम् उदाहरणं दत्तवन्तः। एतावत्पर्यन्तं यत् पठितुं तत्र समस्या अथवा सन्देहः अस्ति प्रष्टुं शक्नुवन्ति। महोदय, सामान्यतया वयं शुश्रूषा इत्युक्ते सेवा इति चिन्तयामः खलु? न, तस्य गुरोः वचने श्रद्धा इति तात्पर्यं, न तु गुरुसेवा इति न। गुरोः समीपे सर्वदा तिष्ठेत् इत्यस्य अर्थः कः? गुरुः यदा तस्य मूड् भवति तदा पाठयति। सः जीवनं पाठयति, व्यवहारं पाठयति, शास्त्रं पाठयति। तस्य वचने अत्यन्तम् इच्छा, श्रवणे इच्छा, तदस्य शुश्रूषा। सा किं भवति, अन्यं पाठयन्नि एव, అంటే గురువుగారు వేరే వాళ్ళకి పాఠం చెప్తేనే మనకు కూడా చెప్పచ్చు. అది కూడా శుశ్రూష ఉండాలి శిష్యుడికి. అంటే నాకు ఇప్పుడు నేను గీతా సోపానం చదువుతున్నాను, దాంట్లో నాకు సందేహం ఉన్న చోటే శ్రద్ధ ఉంటే అది శుశ్రూష అవ్వదు. అధ్యాపకుడు గురువుగారు చెప్పేటువంటి ప్రతి అంశము మీద శ్రోతుం ఇచ్ఛా శుశ్రూష तदस्ति। वस्तुतः सेवा इति अनन्तरलौकिकार्थे प्रसिद्धं जातमस्ति। गुरुशुश्रूषां करोमि इत्युक्ते गुरोः वचने श्रवणे इच्छा अथवा वचनस्य श्रवणे मम इच्छा श्रद्धा इति तात्पर्यम्। कुत्रापि शुश्रूषा इति पठामि चेत् एतदेव विषयं मनसि स्थापयामः वा? शाब्दिकार्थः एषः एव। लोके गुरुशुश्रूषा इति शब्दः अस्ति। गुरोः वचने वचनस्य श्रवणे श्रद्धा इच्छा इत्येव स्वीकरणीयम्। गुरोः पादनोदनं जलदानम् इत्यादिकं तु आङ्गिकतया भवन्ति, तत् न। मुख्यं कुत्र? अत्र अवगतं महोदय। గురుగారు ఎవరికో పాఠం చెప్తూ ఎవరో సందేహం అడిగారు, పక్కన వాళ్ళు వచ్చి ఏదో అడుగుతున్నారు, ఆ టైంలో కూడా చెప్తూ ఉంటారు. అది కూడా వింటూ నేర్చుకోవాలి శిష్యుడు. ఇది గురుకుల పద్ధతిలో. వదతు భగిని జ్యోతిభాయ్. మహోదయ, జుగుప్సా इति पदमपि साङ्प्रत्ययः खलु? सत्यं। जुगुप्सते जुगुप्सति रूपद्वयमस्ति। जुगुप्सा जुगुप्सुः इत्यपि अस्ति। सत्यं। महोदय, अत्र 163 पेज् मध्ये पट् सन् ततः पट् इत्यस्य द्वित्वं भवति इति ब्राकेट् मध्ये अस्ति खलु महोदय, तत् किं महोदय कृपया एकवारं? सर्वं रामायणं श्रुत्वा पुनः भवती पृच्छति। అత్ర పి పఠిషతి అన్న చోట రెండు పాలు వచ్చాయా? రెండో పా ఎక్కడి నుంచి వచ్చింది? ప్రక్రియలో ఏదా బభూవ ఉంది కదా, లిటిలకారం, దాంట్లో రెండు బాలు ఎక్కడి నుంచి వచ్చాయి? ధాతువే ద్విత్వాన్ని, అంటే రెండు ధాతువులుగా వస్తుంది. బ భూ భూ అనంతరం ప్రత్యయం. భూ తర్వాత అల్ప ప్రాణం అవుతుంది భూ. ఊకారం అకారంగా మారుతుంది. బ భూ అనంతరం వా బభూవ అని ప్రక్రియ. అలాగే పఠ సన్, సన్ ఎప్పుడు యాడ్ చేసామో ప్రతి ధాతువు డబల్ అవుతుంది. పఠ్ పఠ్ అనంతరం ఠకారం పోతుంది, ఆ ఈ వస్తుంది పి పఠ. అనంతరం సా ముందర ఠకారంలో ఇకారం వస్తుంది, పిపఠి. ఈ వచ్చింది కాబట్టి ఇక్కడ షా వస్తుంది, పిపఠిష్. అనంతరం టి తహ అంతి, పిపఠిషతి పిపఠిషత పిపఠిషంతి. ఇలాగే అన్ని ధాతుల్లో చూసుకోండి. కర్తుమిచ్చతి చి కీర్ష, చకారము క్రూ క్రూ, ఆ కకారం చకారంగా మారింది. ము ముక్ష ము ము. చిఖాది ఖాద ఖాద, ఖాకారం మళ్ళీ చకారంగా మారింది. వివదిష వద్ వద్. వివక్ష వచ్ వచ్. పిపాస పా పా. దిత్సతి దా
ద సకారంలో తా ఉంది కదా, అది దకారం, రెండో దకారం తకారంగా మారింది సా కారణము చేత. ది దాద అనంతరం ది దా, దాలో అకారం పోతుంది. దిద్ దకారంగా సకార కారణం చేత స్తోషునా శుభ అనే చోట క్షమత చర్తం కాస్త చర్తం వస్తుంది. దా కాస్త తకారంగా మారుతుంది. సో ఏమైంది దిత్సతి అని రూపం. జిగమిషాలో జిగమిష జేతుమిచ్చ జీ జీ, రెండో జీ గాగా మారింది. జిగమిషతిలో గమ్ గమ్, మొదటిగా జీగా మారింది. అలా సన్నులో ధాతువు రెండు రూపాలని పొంది ప్రక్రియలో భాగంగా మారుతుంది, చాలా మార్పులు. అందుకని సంక్షేపంగా చెప్పడం జరిగింది. దాన్నే ద్విత్వము అంటాం. అది లిట్ లకారంలో కూడా వస్తుందని నేను ముందరే చెప్పాను, సన్నులో కూడా వస్తుంది. సన్ దిదృక్ష ద్రష్టు దృశు దృశు ఏమేవ వివందిష వది వది అనంతరం వివంది ఇది రూపం భవతి క్రమ. अन्यः कोऽपि प्रश्नः? भवतु, अहम् अग्रिमं पाठं वदामि. अभ्यासं वयं कुर्मः. इदानीं केवलं पठनेन प्रयोजनं नास्ति, किञ्चित् अभ्यासः अपि करणीयः. बालः सन्देशं पठितुम् इच्छति इति वाक्यं. बालः सन्देशं तत्र कर्ता कर्म तथैव भवति, तत्र समस्या नास्ति. किं करणीयं? पठितुम् इच्छति అనేటువంటిది పిపఠిషతి ఇది పరివర్తనం భవతి. సమస్య కుత్ర ఇత్యుక్తే పిపఠిషా పిపఠిషుః ఇది కథనే పూర్వకర్తృపదం షష్ఠీ విభక్తిం సప్తमी విభక్తిం एवं విభక్తి పరివర్తనం భవతి. కుత్ర ఇచ్ఛా ఇత్యర్థः. ఇచ్ఛుః ఇత్యత్ర సమస్య నాస్తి. పునః కర్తుః एव విశేషణం. బాలः సందేశం పిపఠిషుః, సందేశస్య పిపఠిషుః ఇది వక్తవ్యం. సందేశాన్ని చదవాలనే కోరిక కలవాడు ఇత్యర్థः భవతి. అగ్రే ते सेवां कर्तुम् इच्छन्ति, एतस्य वाक्यं कथं भवति? ते सेवां कर्तुम् इच्छन्ति, ते सेवां शिशीर्षन्ति. వద్దు, మీకు కావాలంటే టేబుల్లో ఉంది, పైనే ఉంది, దాన్ని చూడండి. మొదటి అభ్యాసం కాబట్టి పైన రూపాన్ని చూసి రాయొచ్చు, తప్పులేదు. పరీక్షలో చూడకూడదు. కానీ అభ్యాసం చేసేటప్పుడు మా నాన్నగారు ఎప్పుడు చెప్తుంటారు, విద్యార్థి యొక్క తప్పు ఏమవుతుందిట, యదా వయం పఠితుం వదామः తదా పుస్తకం పిధాయ ఆగతం వా నవతి స్వయం ఆత్మనः పరీక్షణం कर्तुमिच्छति चिकीर्षति वा चिचीकर्षति वा किकीर्षति वा किम् इति चिन्तयति. किन्तु यदा प्रश्नं कृत्वा परीक्षां कुर्मः तदा पुस्तकम् उद्घाट्य द्रष्टुमिच्छति. परीक्षायां न द्रष्टव्यम्, अभ्यासे दृष्ट्वा लिखन्तु, समस्या नास्ति. तर्हि ते सेवां चिकीर्षन्ति इति वाक्यम् उपरि अस्ति टेबल् मध्ये, तद् दृष्ट्वा वदन्तु, समस्या एव नास्ति. अग्रे द्वितीयं वाक्यं, भवन्तः किमपि वक्तुम् इच्छन्ति वा? भवन्तः किमपि विवक्षन्ति किम्? भवन्तः किमपि विवक्षन्ति किं? किं स्थाने वापि भवितुमर्हति, अर्थः समानः. त्वं स्वादुफलं खादितुम् इच्छसि किम्? इच्छसि खलु? त्वं स्वादुफलं चिकादिशसि खलु? चिकादिशसि खलु? पुनः वदामि, भवन्तः किमपि विवक्षन्ति किं? त्वं स्वादुफलं चिखादिशसि खलु? चतुर्थं वाक्यं, वयं विश्वं जेतुमिच्छामः. वयं विश्वं जिगीषामः. वयं विश्वं जिगीषामः इति भवति. सुन्दरं. यूयम् उत्तरं ज्ञातुम् इच्छथ. यूयम् उत्तरं जिज्ञासध्वे. सम्यक्. यतः इच्छथा इति परस्मैपदिरूपं, किन्तु जिज्ञासते इति आत्मनेपदी धातुः. अतः जिज्ञासते, जिज्ञासेते, जिज्ञासन्ते, जिज्ञाससे, जिज्ञासेथे, जिज्ञासध्वे. यूयं खलु बहुवचनम्. अतः यूयम् उत्तरं जिज्ञासध्वे
किं वदामः एतस्य एतदे एतद्वे जिज्ञासध्वे इति लोपं भवति। अग्रे षष्ठं वाक्यं के योद्धुम् इच्छन्ति। के योद्धुं युयुत्सन्ति। पुनः वदन्तु। के योद्धुं युयुत्सन्ति। योद्धुं मास्तु। के युयुत्सन्ति। के युयुत्सन्ति। युद्धं చేయాలనుకుంటారా योद्धुम् इच्छन्ति के युयुत्सन्ति। के अस्तु युयुत्सन्ति इत्येव पर्याप्तं। के युयुत्सन्ति महोदय युयुत्सन्ति न युयुत्सन्तेन महोदय युयुत्सन्ति। प्रथम धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः। तत्र सन् अस्ति। युयुत्सुः इति कर्तृर्थे युयुत्सति युयुत्सतः युयुत्सन्ति इति वाक्यम्। अतः के युयुत्सन्ति इति वाक्यं। तापसाः मोक्षं लब्धुमिच्छन्ति। तापसाः मोक्षं लिप्सन्ति। अन्यः कोऽपि सम्यक् अस्ति। तापसाः मोक्षं लिप्सन्ति लब्धुम् इच्छन्ति लिप्सन्ति इत्यर्थः। अर्जुनः ऐश्वर्यं रूपं द्रष्टुमिच्छति। ऐश्वरं रूपम् अर्जुनः ऐश्वर्यं रूपं दिदृक्षते। ऐश्वर्यं नास्ति ऐश्वरं ममेव उच्चारणदोषः आसीत्। अर्जुनः ऐश्वरं रूपं दिदृक्षते आत्मनेपदिरूपम्। अहं जलं पातुमिच्छामि। अहं जलं पिपासामि। सम्यक्। वयं 100 वर्षाणि जीवितुमिच्छामः। वयं 100 जीविषामः। वयं 100 वर्षाणि जिजीविषामः इति रूपं भवति। एतानि एव भवन्तः यदि शक्नुवन्ति इच्छा इच्छुः इति रूपेणापि अभ्यासं कर्तुं शक्नुवन्ति। नूतन अभ्यासः भवितुम् अर्हति। महोदय वदतु प्रसादराव महोदय। केचन परस्मैपदी धातवः सन्नन्ते आत्मनेपदी रूपं प्राप्नुवन्ति किन्तु आत्मनेपदी धातुः अस्ति लभ तत् तु भवान् उक्तवान् सन्नन्ते लिप्सन्ति इति परस्मैपदी रूपं तत् कथं? तदेव सन् प्रत्ययानन्तरं वस्तुतः पाणिनीयधातुपाठे यद् परस्मैपदी आत्मनेपदी उभयपदी व्यवस्था अस्ति सा न भवति। पुनः प्रत्येकं धातोः सन् प्रत्ययानन्तरं केचन धातवः परस्मैपदीरूपेण केचन आत्मनेपदीरूपेण अपि प्रोक्ताः सन्ति। तत् किम् इति अस्माभिः अनुभवेन पठनं सरलम्। अहम् आदौ उक्तवान् कुत्र परस्मैपदी कुत्र आत्मनेपदी इत्युक्ते यथा वर्धधातुः आत्मनेपदी वा परस्मैपदी वा आत्मनेपदी। एतत् वयं कथं ज्ञातवन्तः इत्युक्ते भवति भवतः भवन्ति वर्धते वर्धेते वर्धन्ते। एवमेव सन् प्रत्ययात् पूर्वं या व्यवस्था अस्ति सा व्यवस्था अनन्तरमपि अस्ति इति न चिन्तनीयं। परिवर्तते। सन् प्रत्ययानन्तरं परस्मैपदी धातवः केचन आत्मनेपदीरूपम् आत्मनेपदी धातवः केचन परस्मैपदीरूपं च प्राप्नुवन्ति इति व्यवस्था। प्रसादराव महोदय। हाँ महोदय परस्मैपदी धातूनाम् आत्मनेपदीरूपे परिवर्तनं तु पुस्तके दत्तं किन्तु विपरीतार्थः न दत्तम् इति कृत्वा अहं पृष्टवान्। यथा लभ धातुः अस्ति खलु तस्य किं रूपमस्ति लभते आत्मनेपदी किन्तु सन् प्रत्यये किं रूपं भवति लिप्सति। जानाति परस्मैपदी किन्तु सनि जिज्ञासते आत्मनेपदी। शृणोति परस्मैपदी किन्तु आत्मनेपदी रूपम् अत्र भवति।
धन्यवादः महोदय, एवं तत्र परिवर्तनं भवति। धन्यवादः। अग्रे मुमुक्षुः दिदृक्षुः इत्येतादृशानां प्रयोगे कर्मपदात् द्वितीया विभक्तिः भवति। यथा जलं पिपासुः बालः तिष्ठति। बालः पिपासुः अस्ति, जलं पिपासुः इति वाक्यं। जलस्य पिपासुः संस्कृतस्य जिज्ञासवः इत्यादि रूपाणि न, जलं पिपासुः इत्येव भवति। बालः जलं पिपासुः, वयं संस्कृतं जिज्ञासवः। पाण्डवाः कौरवाः च युयुत्सवः, युद्धं चिकीर्षवः सन्ति। अत्र युद्धस्य चिकीर्षवः, संस्कृतस्य जिज्ञासवः, जलस्य पिपासवः इति रूपाणि न भवन्ति। कर्मपदं द्वितीयायामेव भवति इति स्मर्तव्यमस्ति। सम्यक्। जलं पिपासुः, संस्कृतं जिज्ञासुः अस्मि, गीतां पिपठिषुः अस्मि। अहं गीतां पिपठिषुः अस्मि इति वक्तव्यं। गीतायाः पिपठिषुः अहम् अस्मि इति न भवति इति एतस्य तात्पर्यम्। आवरणे सूचितपदे अर्थे सन्नन्तं रिक्तस्थाने लिखित्वा वाक्यं पूरयत। यथा योद्धुम् इच्छवः पाण्डवाः समागताः, युयुत्सवः पाण्डवाः समागताः। वाक्यं जागरूकतया पश्यन्तु। पाण्डवाः बहुवचने, योद्धुम् इच्छवः युयुत्सवः, युयुत्सुः एकवचनं, युयुत्सवः बहुवचनं भवति। अत्र द्वितीयं वाक्यं कोऽपि वदतु। विश्वरूपं विश्वरूपं दिदृक्षवे अर्जुनाय भगवान् दिव्यं ददात्। सम्यक्। दिदृक्षवे, दिदृक्षु इति करणीयं, दिदृक्षवे इति चतुर्थी। విశ్వరూపం దిదృక్షవే, చూడాలి అని కోరుకున్నటువంటి అర్జునకు, అర్జునస్య చతుర్థి అస్తి, అర్జునాయ, అత తస్య విశేషణమస్తి దిదృక్షుః। अर्जुनः विश्वरूपं दिदृक्षुः अस्ति। किं कृतवान् भगवान् विष्णुः कृष्णः अर्जुनाय दिव्यं चक्षुः दत्तवान्। तर्हि इदानीं दिदृक्षुः इति पदम् अर्जुनस्य विशेषणम्, अतः अत्र चतुर्थी भवति। विश्वरूपं दिदृक्षवे अर्जुनाय भगवान् दिव्यं चक्षुः अददात् इति रूपं भवति। स्पष्टम्? अग्रिमम्, अहं धार्तराष्ट्रस्य प्रियं समीचीनम्। अहं धार्तराष्ट्रस्य प्रियं चिकीर्षून् निरीक्षे। धृतराष्ट्रस्य ये पुत्राः सन्ति ते धार्तराष्ट्राः, दुर्योधनादयः। तेषां यत् प्रियं कार्यमस्ति तत् ये कर्तुम् इच्छन्ति तान् अहं द्रष्टुम् इच्छामि। नाम दुर्योधनस्य सैन्यम् अहं द्रष्टुम् इच्छामि। धार्तराष्ट्रस्य प्रियं चिकीर्षून् निरीक्षे। तस्यापि मैकान् अस्ति, पश्यन्तु। धन्यवादः। चतुर्थं, पूर्वजैः यथा कृतं तथा कुरु। मुमुक्षुभिः मोक्तुमिच्छुभिः, मुमुक्षुभिः पूर्वजैः यथा कृतं तथा कुरु। अहं नीतिः अस्मि। अहं जिगीषूणां नीतिः अस्मि। अहं जिगीषूणां नत्वं भवति, नीतिः अस्मि। भगवद्गीतायाः एव वाक्यमेतद्। इदानीम् अत्र अंशद्वयं, द्वितीयाविभक्तिविषये नियमं पठितवन्तः, अवधेयम् इत्यत्र। अनन्तरं पञ्चवाक्यानि अभ्यासं कृतवन्तः। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? अस्तु, 17 पाठस्य तृतीयः अभ्यासः किम्? अत्र उदाहरणानि दत्तानि सन्ति, तद्दृष्ट्वा
त्रीणि वाक्यानि पुनः लेखनीयानि। यथा सः पाठं पठितुम् इच्छति इति सामान्यं वाक्यं, नाम सन् पठनात् पूर्वतनं वाक्यम्। इदानीं वयं सन् प्रत्ययं पठितवन्तः, अतः अस्माकं वाक्यं कथं भवितुमर्हति? सः पाठं पिपठिष्यति, सः पाठं पिपठिषुः अस्ति, तस्य पाठस्य पिपठिषा अस्ति, तस्य छात्रस्य पिपठिषा अस्ति। कस्य पिपठिषा अस्ति? पाठस्य पिपठिषा इति षष्ठीविभक्तिः भवति सम्बन्धार्थे। क्वचित् सप्तमी अपि भवितुम् अर्हति, सप्तमी షష్ఠి। చదువు యొక్క ఇచ్ఛ, కోరిక, గ్రంథము యందు ఇచ్ఛ అనేటువంటిది కూడా జరగచ్చు। ఇదానీం అగ్రే ते संस्कृतकार्यं कर्तुम् इच्छन्ति। एकः वदतु त्रीणि वाक्यानि। अहं वदामि वा महोदय? ते संस्कृतकार्यं कर्तुम् इच्छन्ति, सम्यक्, ते संस्कृतकार्यं चिकीर्षन्ति, ते संस्कृत पुनः वदतु। ते संस्कृत महोदय वदतु। ते संस्कृतकार्यं चिकीर्षन्ति, सम्यक्, ते संस्कृतकार्यं चिकीर्षवः सन्ति, उत्तमम्। तेषां संस्कृतकार्यस्य चिकीर्षा अस्ति। उत्तमं। कार्ये इत्यत्रापि दोषः नास्ति, भावः सप्तम्यामपि शक्यते, षष्ठी, इदानीं वयं षष्ठीमेव पठामः। तेषां संस्कृतकार्ये चिकीर्षा अस्ति, संस्कृतकार्यस्य चिकीर्षा अस्ति। सुन्दरम्। अग्रे अन्यः एकः वदतु। अहं गणितं पठितुम् इच्छामि। अहं वदामः महोदय। अहं गणितं पिपठिष्यामि, अहं गणितं पिपठिषुः अस्मि, मम गणितस्य पिपाठिषा अस्ति। पुनः अन्तिमं पुनः वदतु। मम गणितस्य पिपठिषा अस्ति। पिपठिषा अस्ति। మొదటిది హ్రస్వం ఇప్పుడు పిపఠిషా। సుందరం। అగ్రే యూయం విశ్వం జేతుం ఇచ్చత కిం? एतद् वाक्यं कः वदति? वदतु। यूयं विश्वं जेतुम् इच्छता किं? यूयं विश्वं जिगीषथ किं? जिगीषथ। अस्तु। जेतुम् इच्छा जिगीषति, जिगीषथ। यूयं विश्वं जिगीषथ किं? यूयं विश्वं जिगीषवः थः। जिगीषवः किं? पर्याप्तं। पुनः किमर्थं? जिगीषवः किं? जिगीषवः किं? महोदय। तदनन्तरं युष्माकं विश्वस्य जिगीषा अस्ति। जिगीषा अस्ति किं? जिगीषा अस्ति। सम्यक्, उत्तमम्। धन्यवादः। अग्रे वयं सत्यं वक्तुम् इच्छामः। कः वदति? वयं सत्यं विवक्षामः। पुनः पुनः विवक्षामः। सम्यक्, विवक्षामः। वयं सत्यं विवक्षवः। विवक्षवः। वयं सत्यस्य विवक्षा। अस्माकं सत्यस्य विवक्षा अस्ति। अहमपि वयमपि षष्ठी भवति खलु? षष्ठी। आम्। विवक्षा इत्यत्र विवक्षा कर्तृपदं, विवक्षा अस्ति। तर्हि विवक्षा अस्ति न भवति खलु? एकस्मिन् वाक्ये कर्तृपदद्वयं न भवति, अतः तत्र षष्ठी करणीयम्। వివక్ష అస్తి, కోరిక ఉంది. ఎవరిది? రాముడికి, కృష్ణుడికి, నాకు, నీకు, ఏవం వాక్యం తత్ర యోజనీయం భవతి। యతః ఏకస్మిన్ వాక్యే ఏకం ముఖ్యం క్రియాపదం, ఏకः एव कर्ता भवति, कर्तृद्वयं न भवति। सम्यक्। कोष्टके स्थितेन पदेन उचितविभक्त्यन्तेन वाक्यं पूरयत। सप्तदशपाठस्य चतुर्थः अभ्यासः। जिजीविषा, जीवितुम् इच्छा। प्रथमं पदस्य अर्थः स्मर्तव्यः। युयुत्सा, योद्धुम् इच्छा। दिदृक्षा, द्रष्टुम् इच्छा। पिपठिषा, पठितुम् इच्छा। बुभुक्षा, भोक्तुम् इच्छा।
जिगीषा जेतुमिच्छा, जिजीविषा इत्युक्ते जीवितुमिच्छा, जिगीषा इत्युक्ते जेतुमिच्छा, अनयोः मध्ये भेदः। लिप्सा लब्धुम् इच्छा, एतानि रूपाणि सन्ति। इदानीं वयं चिन्तयामः, छात्राः जिज्ञासया पठन्ति, बहुवचने, एकवचने छात्रः जिज्ञासया पठति। अत्र विभक्तिः अपि स्वयं योजनीया अस्ति। कृषीवलाः उत्तमफलस्य लिप्सया लिप्सया कृषिं कुर्वन्ति, लब्धुम् इच्छया इति भावः। कृषीवलाः उत्तमफलस्य लिप्सया कृषिं कुर्वन्ति। सुन्दरम्। अग्रे अर्जुनस्य सत्यां कृष्णः विश्वरूपं दर्शितवान्। दिदृक्षायां सत्यां कृष्णः विश्वरूपं दर्शितवान्। समीचीनम्। अत्र सति सप्तमी प्रयोगः अस्ति स्त्रीलिङ्गे। अर्जुनस्य दिदृक्षायां सत्यां कृष्णः विश्वरूपं दर्शितवान्। नाम अर्जुनस्य यदा द्रष्टुम् इच्छा आगता आसीत् तदा कृष्णः विश्वरूपं दर्शितवान् इति यदा तदा वाक्यस्य सति सप्तमी प्रयोगं वयं कृतवन्तः, तदत्र अस्ति। अग्रे कौरवाः पाण्डवाः च युयुत्स्यया कुरुक्षेत्रम् आगताः। युयुत्सया लतया इव युयुत्सया कुरुक्षेत्रम् आगताः। समीचीनं। सैनिकाः जिगीषया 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 युज्यन्ते। जिगीषया युज्यन्ते। जिजीविषा इति न वक्तव्यं। जेतु ते जीवितुमिच्छया युद्धं न कुर्वन्ति, जेतुमिच्छया युद्धं कुर्वन्ति। अनयोः मध्ये सः भेदः अस्ति। जिजीविषा इत्युक्ते బతకడానికి పనులు చేస్తారు, యుద్ధం చేస్తారు. వాళ్ళు బతకడానికి యుద్ధం చేయరు, గెలవడానికి యుద్ధం చేస్తారు. ఏవం భేదः अस्ति। अतः सैनिकाः जिगीषया युध्यन्ते। छात्राणां ज्ञात्वा आचार्यः नितरां तुष्टः। पिपठिषा ज्ञात्वा इति न भवति, पिपठिषां ज्ञात्वा यथा कर्मपदं भवति, द्वितीया विभक्तिः। छात्राणां पिपठिषां ज्ञात्वा आचार्यः नितरां तुष्टः। अग्रे षष्ठं वाक्यं, ते शमनाय खादन्ति। समीचीनं। शमनाय खादन्ति। सुन्दरं। सर्वे एव कार्यं कुर्वन्ति। जीवितुम् इच्छा अन्ते जिजीविषाय एव कार्यं कुर्वन्ति। सर्वे जिजीविषया एव कार्यं कुर्वन्ति। जीवितुम् इच्छया तृतीया विभक्तिः अत्र भवति, एव कार्यं कुर्वन्ति। जीवनं कर्तुम् इच्छया एव वयं सर्वाणि कार्याणि कुर्मः इति तात्पर्यम्। अग्रे सप्तदशपाठस्य पञ्चमः अभ्यासः, अधः निर्दिष्टानां शब्दानां सूचित, तस्यापि मैकानस्य पश्यन्तु, आवरणे विभक्तिसङ्ख्या सूचिता अस्ति। यथा पिपासुः षष्ठी विभक्तिः, पिपासोः, पिपास्वोः, पिपासूनां, गुरोः, गुर्वोः, गुरूणाम्, उकारान्तशब्दः। इदानीम् अत्र जिज्ञासात् आकारान्तः तृतीया विभक्ति, तस्य रूपाणि कोऽपि वदति? जिज्ञासया जिज्ञासाभ्यां जिज्ञासाभिः। जिज्ञासया जिज्ञासाभ्यां जिज्ञासाभिः। सुन्दरम्। अग्रे पिपठिषुः चतुर्थी विभक्तिः, गुरवे पिपठिषवे पिपठिषुभ्यां पिपठिषुभ्यः पिपठिषवे पिपठिषुभ्यां पिपठिषुभ्यः, गुरवे गुरुभ्यां गुरुभ्यः, एवं रूपाणि भवन्ति। पिपठिषवे पिपठिषुभ्यां पिपठिषुभ्यः, गुरुभ्यः। चिकीर्षुः प्रथमा विभक्तिः, चिकीर्षुः चिकीर्षवः गुरुः गुरवः, चिकीर्षुः चिकीर्षवः। जिजीविषुः पंचमी विभक्तिः, जिजीविषोः जिजीविषुभ्यां जिजीविषुभ्यः। सम्यक्। जिजीविषोः गुरोः
हेतोः जिजीविषुभ्यां गुरुभ्यां गुरुभ्यः जिजीविषुभ्यः एवं रूपाणि भवन्ति। सम्यक्। एकं किञ्चिदेकं श्लोकं पठामः। चाटुश्लोकः। प्रवर्तनार्थमारम्भे मध्ये त्वौषधहेतवे बहुमानार्थमन्ते च जिहीर्षन्ति चिकित्सकाः। प्रवर्तनार्थम् आरम्भे मध्ये तु औषधहेतवे बहुमानार्थम् अन्ते च जिहीर्षन्ति चिकित्सकाः। वैद्याः किं कुर्वन्ति यदा चिकित्सां कुर्वन्ति इति विषये एकः श्लोकः अस्ति। अर्थं पश्यन्तु एकवारं। वैद्याः चिकित्सायाः आरम्भं कर्तुम् आदौ धनमपेक्षन्ते। एतावत् फीस् ददातु इति पृच्छन्ति। चिकित्सायाः मध्ये औषधस्य हेतोः धनम् अपहर्तुम् इच्छन्ति। नाम प्रथमं द्रष्टुं रोगः कः, कीदृशसमस्या अस्ति इति विषये वक्तुं तैः किं क्रियते, धनं स्वीक्रियते। दर्शनानन्तरं किं कुर्वन्ति, भवतः एतस्य रोगस्य निमित्तं एतदौषधं दातव्यम्, औषधस्य मूल्यम् एतावत् इति अपहर्तुम् इच्छन्ति। प्रवर्तनार्थम् इत्युक्ते प्रोसीड् निमित्तं, नाम कार्यस्य आरम्भार्थं प्रवर्तनार्थम् आरम्भे। मध्ये तु किं कुर्वन्ति, औषधहेतवे औषधस्य हेतोः एतस्य औषधस्य एतावत् मूल्यम् इति धनम् अपहर्तुम् इच्छन्ति। चिकित्सा यदा समाप्ता भवति तदा तु बहुमानार्थम्, अरे भवतः रोगः शीघ्रम् अपगतः अस्ति भो, अतः भवान् सन्तुष्टः अस्ति, भवतः रोगम् अहम् अल्पेन प्रयासेन निष्कासितवान्, पश्यतु भवतः दुःखं सर्वम् अपहृतवान्, अतः भवान् मम उपरि किं वदामः, श्रद्धां करोतु अथवा मम उपरि प्रीतिः भवतु, मम स्मरणं भवतः भवेत्, अतः किमपि बहुमानार्थं धनं ददातु इत्यपि धनम् इच्छन्ति। एवं बहुमानार्थम् अन्ते च जिहीर्षन्ति, हर्तुम् इच्छन्ति। जिहीर्षति हर्तुं, हरति हरतः हरन्ति इति धातुः अस्ति खलु, तस्य रूपमस्ति जिहीर्षन्ति, हर्तुमिच्छन्ति जिहीर्षन्ति चिकित्सकाः। एवं च वैद्याः येन केनापि प्रकारेण रोगिणां धनम् अपहर्तुमेव इच्छन्ति इत्यत्र जिहीर्षन्ति इत्यत्र सन्प्रत्ययः अस्ति। एतद् आनन्दार्थं हास्यश्लोकः, न तु सर्वत्र एतद् इम्प्लै भवति इति न चिन्तनीयं। सामान्यतया लोके वयं बहून् पश्यामः, वैद्याः आरम्भे फैल्, इदानीन्तन तु प्रत्यक्षं वयं पश्यामः, किं प्रथमं गच्छति फैल् स्वीकरणीयं, फैल् निमित्तं 200 RPL, लघु हास्पिटल् चेत् 200, बृहत् हास्पिटल् चेत् 1000 पर्यन्तं प्रथमम्। एतत् किमर्थं, केवलं दर्शनार्थम्। अनन्तरम् औषधस्य निमित्तम् औषधं रिसिप्ट् लिख्यते, तन्निमित्तं पुनः। अनन्तरं टेस्ट् एतत् तत् एवं भिन्नभिन्नकारणैः धनं जिहीर्षन्ति चिकित्सकाः इति आधुनिकः एव श्लोकः। प्राचीनकाले अपि यदा कदापि लोके 100 जनाः सन्ति इत्युक्ते 10% जनाः लोभिनः भवन्त्येव। इदानीं तु सः लोभः अधिकः जातः, बहुत्र दृश्यते, न केवलं वैद्यशास्त्रे अपि तु सर्वत्र। उदाहरणार्थं गणेशचतुर्थीदिने वयं पुष्पाणि क्रीतवन्तः। सामान्यतः दिनद्वयपूर्वं पुष्पाणां मूल्यम् अथवा फलानां मूल्यं 100 रूप्यकाणि चेत् गणेशचतुर्थीदिने 200, 300, 400 इति मूल्येन क्रयणं कुर्वन्ति। जनानां स्वभावः सः जातः, तत्र सर्वेपि धनं जिहीर्षन्ति, अस्माकं कोशात् धनं जिहीर्षन्ति लोके सर्वेपि। अत्र वैद्यस्य एकम् उदाहरणं दत्तमस्ति। प्रवर्तनार्थम् आरम्भे मध्ये तु औषधहेतवे बहुमानार्थम् अन्ते च जिहीर्षन्ति चिकित्सकाः इति। अत्र कोऽपि प्रश्नः अस्ति वा कस्यापि? महोदय, जिहीर्षन्ति विवरणं धातुः कः तत्र? हरति हरतः हरन्ति इति धातुः अस्ति खलु, हरति हरति धातुः। हर्तुम् इच्छति जिहीर्षति।
धन्यवादः महोदय। महोदय महोदय वदतु। प्रश्नपत्रे एकः सन्देहः अस्ति महोदय। एतत् समाप्य आरम्भं गच्छामः। एकवारम् इतोपि अग्रे किमस्ति इति दृष्ट्वा त्यजेत् इति वाक्यं दत्तम्। एकवारं महोदय, कृष्णमहोदय, निमेषद्वयम् एतत् समापयामः, अनन्तरं प्रश्नपत्रं गच्छामः। अग्रे अस्माकं कर्मण्येवाधिकारस्ते इति पाठः अस्ति कारकविषये। कारकविषये वयं पूर्वमपि पठितवन्तः। कारकव्यवस्था अथवा विभक्तिव्यवस्था द्विधा भवति, उपपदविभक्तिः कारकविभक्तिः इति विषये। तद्वयम् अग्रिमकक्षा किं श्वः आगन्तुं शक्नुवन्ति सर्वेपि कक्षाम्? आं महोदय, श्वः अपि अस्माकं कक्षा अस्ति। श्वः एतं पाठं पठामः। इदानीं कृष्णमहोदय वदतु भवान्। प्रश्नः कः भवतः? जनः सर्वदा नैष्कर्म्यं त्यजेत् इति वाक्यं दत्तं परिष्कर्तुं अत्र कः दोषः अस्ति महोदय? प्रश्नः अस्ति भवतः गीताप्रवेशः। प्रश्नसङ्ख्या प्रथमप्रश्ने 12तमः प्रश्नः अस्ति, प्रथम एव। अत्र भवतः उत्तरं किमिति वा प्रश्नः? कः प्रश्नः? एतत् शुद्धं करोतु इति खलु? शुद्धं कर्तुं दत्तं महोदय। नैष्कर्म्यम् इति न भवति, नैष्कर्म्यत्वम् अथवा नैष्कर्म्यता इति भवति। तद् तद्धितप्रत्ययेषु आगच्छति महोदय। अग्रे अस्माभिः पठनीयं खलु तद्धितप्रत्ययः, तत्र आगच्छति नैष्कर्म्यता। अस्तु, धन्यवादः। तत्र आगच्छति, तत् पठामः। धन्यवादः महोदय। प्रसादराव महोदय वदतु। भगवद्गीतायाम् अस्ति लिप्सते न स पापेन पद्मपत्रमिवाम्भसा। तत्र लिप्सते धातुः कः महोदय? लभधातुः नास्ति, लेपनमिति शब्दः अस्ति खलु, सः धातुः। पापम् अण्ठु इत्यर्थः तत्र। तत्र धातुः कः महोदय? लिपधातुः, लिप्सति लिप्सतः लिप्सन्ति इत्येव धातुः। लिपधातुः वर्तमानकालः अस्ति तत्र। धन्यवादः महोदय। लेपनम् इत्यर्थः अस्ति खलु तेलुगुभाषायां, संस्कृते च सः धातुः। धन्यवादः। వాటికి పాపం ఎటువంటిది అంటదు ఇత్యర్థే अस्ति। तर्हि अद्य अत्र वयं कक्षां समापयामः। पुनः श्वः 6:30 वयं पठामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। कृपया यत् पठितवन्तः तद् अभ्यासं कृत्वा आगच्छन्तु, येन नूतनपाठे पुनः विस्मरणं न भवति। सम्यक्, शुभरात्रिः महोदय। नमस्तङ्गश्लोकस्य श्वः आर्दौ तत् कृत्वा अग्रे गच्छामः। आं धन्यवादः। समासविग्रहवाक्यादिकं कृत्वा अग्रे गच्छामः। धन्यवादः धन्यवादः महोदय। धन्यवादः महोदय। कल्पितवती महोदय चन्द्रशेखर महोदयस्य कृते इदानीं खलु अहमपि पश्यामि, वार्तां करोमि, पुत्रकेन्द्रम् इत्यादिकं सर्वं। रमादेवी भगिन्या सह वार्तां कृत्वा मह्यं वैयक्तिकरूपेण सन्देशं स्थापयतु भवति। तदैव महोदय, धन्यवादः, नमस्कारः। राम राम महोदय। शुभरात्रिः। राम राम। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय।